शशकः निवसति, शशकः शयनं करोति, पर्णा पतति, शशकः भीत भवति, शशकः धावति, शृङ्गालः गच्छति, शशकः वदति, आकाशः पतति, शृङ्गालः धावति, शृङ्गालः अनुधावति, वानरः गच्छति, शशकः वदति। કોણ સસલાને બોલવાનું છે? ધાતો હા ધાવતુ ભીત શશકः धावति, शृङ्गालः अनुधावति, वानरः अपि अनुधावति, सिंहः गच्छति, सिंहः वदति किमर्थ धावति, शशकः वदति सिंह भ्राता धावतु, आकाश पतति, सिंह वदति आकाश पतति वा कुत्र पतति, शशकः गच्छति, हलो जवानु से शशक, सिंह अपि गच्छति, शशकः वृक्ष समीपं गच्छति, सिंह वदति कुत्र, शशकः किमपि न वदति, सिंह हसति, शशकः पलायनं करोति,